अथ श्री राधा कृपा कटाक्षस्तोत्रम्। महादेव उवाच। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत् करे प्रभूतसम्पदालये कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलं प्रसङ्गभृङ्गुरा भ्रुवां सविभ्रमं सत्सम्भ्रमं दृगन्तबाणपातने निरन्तरं वशीकृत प्रतीतनन्दनन्दने कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि शारदेन्दुमण्डले विचित्रचित्र सञ्चरच्चकोरशावलोचने कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्य कामकेलिकोविदे कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भ कुम्भिकुम्भसुस्तनि प्रशस्तमन्दहास्यचूर्ण पूर्णसौख्यसागरे कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरी तरङ्गरङ्गदौर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्नि मलन्मनोज्ञमुग्धमोहनाश्रये कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। कदा करिष्यसीह मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिति सलोलनीलकुन्तल प्रसूनगुच्छगुम्फिते कदा करिष्यसीह मां कृपाकटाक्षभाजनम्।
कदा करिष्यसीह मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमान् पुष्पमेखलागुणे प्रशस्तरत्नकिङ्कणी कलापमध्यमञ्जुले अशेषहावभावधीर हीरहारभूषिते प्रभूतशातिकुम्भकुम्भ कुम्भिकुम्भसुस्तिनि प्रशस्तमन्दहास्यचूर्ण पूर्णसौख्यसागरे कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् मृणालवालवल्लरीतरङ्गरङ्गदौलते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्नि मलन्मनोज्ञ मुग्धमोहनाश्रये कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिति सलोलनीलकुन्तल प्रसूनगुच्छगुम्फिते कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमान् पुष्पमेखलागुणे प्रशस्तरत्नकिङ्कणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिका वरोहसौभगोरुके कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जु नूपुराव स्खलत् समाजराजहंसवंश निक्वणातिगौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चिजावरप्रदे अपारसिद्धिरिद्धिदिग्ध सम्पदां कुलीनखे कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् कदा करिष्यसीह मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमस्तुते।
इतीदमद्भुतं स्तवं निशिम्य भानु नन्दिनी करोति सन्ततं जनं कृपाकटाक्षभाजनम् इतीदमद्भुतं स्तवं निशम्य भानुनन्दिनी करोति सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदेव सञ्चित त्रिरूपकर्मनाशनं लभेत्तदा व्रजेन्द्रसूनु मण्डलप्रवेशनम् भवेत्तदेव सञ्चित त्रिरूपकर्मनाशनं लभेत्तदा व्रजेन्द्रसूनु मण्डलप्रवेशनम् राकायां च सितष्टम्यां दशम्यां च विशुद्धधी एकादश्यां त्रयोदश्यां च पठेत् साधकसुधी राकायां च सितष्टम्यां दशम्यां च विशुद्धधी एकादश्यां त्रयोदश्यां यः पठेत् साधकसुधी यं यं कामयते कामं तं तं प्राप्नोति साधक राधाकृपाकटाक्षेण भक्तिः स्यात् प्रेमलक्षणा यं यं कामयते कामं तं तं प्राप्नोति साधक राधाकृपाकटाक्षेण भक्तिः स्यात् प्रेमलक्षणा उरुमात्रे नाभिमात्रे हृन्मात्रे कण्ठमात्रिके राधाकुण्डजले स्थित्वा यः पठेत् साधकशतम् उरुमात्रे नाभिमात्रे हृन्मात्रे कण्ठमात्रिके राधाकुण्डजले स्थित्वा यः पठेत् साधकशतं तस्या सर्वार्थसिद्धिः स्यात् वाञ्छितार्थफलं लभेत् ऐश्वर्यं च लभेत् साक्षात् दृश्या पश्यति राधिकां तस्य सर्वार्थसिद्धिः स्यात् वाञ्छितार्थफलं लभेत् ऐश्वर्यं च लभेत् साक्षात् दृश्या पश्यति राधिकां तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिप अतः परतरं प्राप्यं वैष्णवानां न विद्यते नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिप अतः परतरं प्राप्य वैष्णवानां न विद्यते तेन सा तत्क्षणादेव तुष्टा दत्ते महावरान् येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिप अतः परतरं प्राप्यं वैष्णवानां न विद्यते नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिप अतः परतरं प्राप्य वैष्णवानां न विद्यते वैष्णवानां न विद्यते वैष्णवानां न विद्यते इति ऊर्ध्वाम्नयत्
तंत्रे शिव गौरी संवादे श्री राधा कृपाट कटाक्ष स्तोत्रम संपूर्णम। ओम श्री राधा श्री कृष्णाय नमः। ओम श्री राधा श्री कृष्णाय नमः। राधे तुम बड़ भागिनी, कौन तपस्या कीन, तीन लोक तारन तरन, सो तेरे आधीन। राधे तुम बड़ भागिनी, कौन तपस्या कीन, तीन लोक तारन तरन, सो तेरे आधीन। सो तेरे आधीन राधिके, सो तेरे आधीन। श्री राधे श्री राधे श्री राधे श्री कृष्णाय नमः। श्री राधे श्री कृष्णाय नमः। श्री राधे श्री कृष्णाय नमः। श्री राधे।